नमो नमः मित्राणि, अहं प्राणानन्दरथः वेलूरुतः स्वविचारान् स्थापयामि। ईदृशः अस्ति श्रीमद्भगवद्गीतायां प्रथमाध्यायः एव विषादयोगरूपेण एव अभिहितः। केचन व्याख्याकारः प्रथम अध्यायं व्याख्यानरूपेण न गणयन्ति, अर्थात् तेषां व्याख्याने प्रथम अध्यायः न एव विद्यते, यथा शङ्कराचार्येण अपि न कृतः। अनेकैः टीकाकारैः व्याख्याकारैः न कृतः। कारणं तु प्रथमाध्यायः यद्यपि गीतायाः आमुखः अस्ति, परन्तु भाषायाः सरलकरणात् सरलबोधगम्यात् एव व्याख्यानस्य आवश्यकता नासीत् इति तेन कथितं व्याख्याकारैः न कृतमस्ति। द्वितीयाध्यायं स्वीकृत्य सर्वे एव एकादशश्लोकात् एव शङ्कराचार्येण एकादशश्लोकात् एव व्याख्यानं प्रारब्धम्। अनेकेपि एकादशश्लोकतः एव स्वविचारान् प्रस्तुतं कुर्वन्ति। द्वितीयाध्याये अर्जुनाय आत्मनः ज्ञानप्रदानपुरस्सरं वेषाणां निग्रहणार्थम् एव उपदेशः प्रदत्तः अस्ति। एकसप्ततिश्लोके एव निर्यासरूपेण कथितमस्ति, विहाय कामान् यः सर्वान् पुमान् चरति निःस्पृहः, यः कामान् विहाय सकलाः कामनाः परित्यज्य सकलाः इच्छाः परित्यज्य निःस्पृहः स्पृहारहितत्वेन उदासीनभावनया जया जयं सुखासुखं परित्यज्य यः स्वकर्तव्यं निर्वहति, यस्य मनसि निर्ममः अर्थात् ममताशून्यता विद्यते, ममत्वस्य भावना न विद्यते अर्थात् कर्तृत्वरूपस्य भावस्य अहङ्कार न विद्यते, अहङ्करोमि इति एव कर्तृत्वाभिमानः, कर्तृत्वस्य अभिमानः यस्य मनसि न विद्यते, यः निरहङ्कारः वर्तते यस्य मनसि गर्वम् अहङ्कार इत्यादयः न भवन्ति, अहङ्करोमि इति वृथाभिमानः यस्य मनसि न वर्तते स एव परमां शान्तिं प्राप्नोति इति भगवता श्रीकृष्णेन कथितम्। अर्थात् हे अर्जुन, त्वं निष्कामो भव, कर्तव्यकरणसमये कामनाः परित्यज्य जयस्य पराजयस्य भावनां परित्यज्य मनसि स्पृहा परित्यज्य
अहंकारस्य दर्पस्य कर्तृत्वरूप अभिमानस्य सर्वाः भावनाः परित्यज्य कर्म कुरु अवश्यं परमानन्दः मोक्षः महानन्दः निर्वाणम् आगमिष्यति इति भावः। श्लोकः ईदृशः अस्ति, विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कार स शान्तिरमधिगच्छति। नमो नमः।